हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 25तमं दिनं लिङ्गसङ्ख्याकारकान्वितं द्रव्यं यस्य लिङ्गं भवति, यस्य संख्या भवति, यस्य कारकत्वं भवति तत् द्रव्यं नाम्ना ज्ञायते। उदाहरणमेकं स्वीकुर्मः। पुस्तकम् इति अस्ति। पुस्तकम् इत्यस्य लिङ्गं किञ्चित् लिङ्गम् अस्ति। पुस्तकम् इति नपुंसकलिङ्गे शब्दः लिङ्गम् अस्ति। तद्वतेव संख्या अपि अस्ति। एकं पुस्तकं, द्वे पुस्तके, त्रीणि पुस्तकानि, तत्र संख्या अपि वर्तते। पुनः तत्र कारकत्वमपि भवति। पुस्तकम् अस्ति इत्यत्र कर्तृकारकं। पुनः पुस्तकं क्रीणामि तत्र कर्मकारकं। पुनः पुस्तकेन पठामि तत्रापि करणकारकम्। एवं तत्र कारकत्वमपि अस्ति। अतः पुस्तकम् इति कश्चन पदार्थः तत् द्रव्यम् इति नाम्ना ज्ञायते। अतः अद्रव्यम् इत्युक्ते येषाम् एतादृश गुणाः न सन्ति तत् असत्त्वम् इति उच्यते। इत्युक्ते अद्रव्यं तद् द्रव्यं नास्ति इति उच्यते। अतः अत्र ये शब्दाः विद्यमानाः सन्ति, यदि तेषाम् अर्थः अथवा यदि तेषां प्रयोगः कस्यचित् द्रव्यस्य कृते भवति तर्हि तदानीं ते शब्दाः निपाताः न भवन्ति। यदि अद्रव्यार्थे तेषां प्रयोगः भवति तदानीमेव ते निपाताः कथ्यन्ते इति अस्य सूत्रस्य अर्थः। इदानीं प्रश्नः स्यात्, अत्र विद्यमानाः सर्वे अपि शब्दाः अव्ययशब्दाः एव सन्ति। यदि अव्ययं भवति तर्हि तत्र संख्या न भवति, लिङ्गं न भवति, तर्हि तथैव तत्र कारकत्वमपि न भवति। अत्र च इति स्वीकुर्मः चेत् तत्र च इत्यत्र लिङ्गं नास्ति, संख्या नास्ति, कारकत्वं नास्ति। तद्वदेव अन्यानि अव्ययपदानि अपि अत्र भवन्ति खलु। तर्हि तत्र असत्त्वे इति किमर्थम्? असत्त्वे इति पदं विहाय अपि तत्र अर्थः गम्यते खलु इति चेत् तथा नास्ति। अत्र केचन शब्दाः भाषायां सन्ति, ते शब्दाः अव्ययरूपेण अपि भवन्ति, तथा अनव्ययरूपेण अपि तेषां प्रयोगः भवति। अत्र उदाहरणम् अत्रैव स्वीकुर्मः। च वा आ इत्यत्र पशु इत्येतत् पदमपि तत्र वर्तते। अत्र पशु इत्यस्य बहवः अर्थाः सन्ति। तत्र पशु सामान्यतया किम् अवगच्छामः? पशु इत्यनेन जन्तुवाचकशब्दः पशु इति। पशवः सन्ति, पशुः अस्ति इत्येवं वयं प्रयुज्महे। तत्र द्रव्यार्थे सः शब्दः प्रयुक्तः भवति। इत्युक्ते पशुः, एकः पशुः, द्वौ पशु, त्रयः पशवः, तत्र संख्या अस्ति। पशुः इति तत्र किञ्चन लिङ्गमपि अस्ति, पुनः तत्र कारकत्वमपि भवति, अतः द्रव्यमस्ति। पुनः पशु इति अपरः शब्दः अपि अस्ति शास्त्रे, वाङ्मये। तस्य कः अर्थः इत्युक्ते सम्यक् इत्यस्मिन् अर्थे पशुशब्दः प्रयुज्यते। उदाहरणं बालकः पशु पठति इति प्रयोगं कर्तुं शक्नुमः। बालकः सम्यक् पठति इत्यत्र बालकः पशु पठति। तत्र पशुशब्दः जन्तु अर्थे न भवति, परन्तु सम्यक् अर्थे पशुशब्दः भवति। यत्र तत्र इदानीं सम्यक् इति अर्थं स्वीकुर्मः चेत् सम्यक् इत्यस्य लिङ्गमस्ति वा, संख्या अस्ति वा, कारकत्वम् अस्ति वा? नास्ति। सर्वत्र सम्यक् इति वदामः। तद्वदेव पशुशब्दः अपि भवति। यदि तादृश सम्यक् अर्थे पशुशब्दः भवति तदानीं पशुशब्दः निपातः भवति। अन्यत्र यदि द्रव्यार्थे अयं पशुः इति प्रयोगं कुर्मः चेत् तदानीं तत्र निपातसंज्ञा तस्य न भवति। तद्वतेव अपरमपि अत्र उदाहरणं पश्यामः। कुत्र इति उदाहरणम्। अत्र कुत्र इत्यत्रापि कुत्र इति किञ्चन अव्ययं। तत्र लिङ्गं नास्ति, संख्या नास्ति। तत्र तदानीं कुत्र इति निपातः भवति। परन्तु कुत्र इति अन्यः अपि शब्दः भवितुम् अर्हति। कथमिति चेत् कुं त्रायते इति कुत्रः। अत्र कुं नाम पृथ्वीं त्रायते, सः कुत्रः इत्युक्ते नृपः। नृपशब्दस्य पर्यायशब्दः कुत्रः भवितुम् अर्हति। तत्र कुत्रः तदानीं कुत्रः इत्यत्र
एकः कुत्रः अस्ति, द्वौ कुत्रौ, अत्र अनेके कुत्राः, एवं संख्या तत्र भवति, कुत्रः कुत्रौ, अनन्तरं कुत्रः कुत्रं कुत्रेण, एवं तत्र का विभक्ति रूपाणि भवन्ति. अतः तदानीं कुत्रः आगच्छति इति वदामः चेत् तदानीं निपातसंज्ञा न भवति. तदानीं तत्र द्रव्यार्थे कुत्र शब्दः प्रयुक्तः, अतः तत्र निपातसंज्ञा न भवति. यत्र अद्रव्यार्थे पुस्तकं कुत्र अस्ति तदानीं तत्र निपातसंज्ञा भवति. सो एतत् स्पष्टम् इति अहं चिन्तयामि. So there are many such words we can find. They play dual role, one as avyayam and another as non-avyayam. So when it is used as non-avyayam, we cannot call them as nipata. When they are used as avyayams, then only we can call them as nipatas. So hope this is clear. It's a very simple sutram, nothing much. And the chadi gana is a kind of infinite gana. So though we are able to collect and put most of the words together in the chadi gana, but still the gana is infinite. So any avyayams can get into this gana, they can get the name called nipata. So such a gana where it doesn't have the defined list of words under it, such a gana is called as akriti gana. So akriti gana means which doesn't have a finite number of words. Okay, and the next one is okay, there is a question, what does nipata mean? So nipataha iti sanya vartate. So yatha vriddhihi gunaha iti sanya bhavati, tadvativa nipataha iti sanya bhavati. So any shastriya sanya we cannot get the meaning of it actually. So what's the vriddhi? In Laukika we have different meaning of vriddhi, but in the Shastra vriddhi means only 3 letters. And similarly for guna we have in the Laukika we have guna, we have different meanings for guna, but in the Shastra guna means again another 3 letters. The same way the nipata is also one sanya which is given for the chadi gana. So now the another thing, as you already brought this point, like what does it mean? The nipata generally means nipatyate iti nipataha iti uchyate. So one which is non-derivable or which is already there in the language, and we don't really have to derive them. So cha, va, ha, it's already there in the language. We don't need to derive from any dhatus and give some meanings. It's already used in the language and we directly take them as granted. So we call it as nipatas. So you can also justify like that, but any sanya we never do such analysis, but for nipatas you can still derive some such meaning. Okay, another question, chadi and nipata are the same sanya, right? No, chadi is the gana which has some set of words, and nipata is the name given for those set of words. So you can also, because the reason is, you see the adhikara, the nipata is not in this sutram. The nipata comes from the previous sutrams. That means it's the adhikara sutram. That means there are bunch of sutrams, and whatever is instructed by all those sutrams, they all get the nipata sanya. So not just chadis alone will not get nipata sanya. So nipata is a very bigger set, and a subset is chadi, you can say. A chadi gets 2 names. You can also say it's a chadistaha shabdaha, and you can also say it's a nipata. Both the names are, but that means all the chadi gana shabdas are nipatas, but not all nipatas chadis. So hope this is clear. But chadi is not a name. It is just a gana which is starting with cha. How to relate nipata to asatve? So we don't relate nipata to asatve. We relate chadi gana shabdas with asatvartha. If any chadi gana shabdas are used in asatvartha, they are called as nipatas. So nowhere the asatva nipatas related, but whatever is in the chadi gana, if they are used in adravyartha, then they are called nipatas. Astu, dhanyavadaha. Vayam agrimakakshayam melishyamah.